ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಹರ್ಷಣ ಹಾಗೂ ವಜ್ರಯೋಗದ ಈಶನಿವಾರ ನಾವು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಪಂಚಮ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಶ್ರೀ ಅಂದರೆ ಧನಲಾಭವಾಗುತ್ತದೆ. ಸೈಟು ಖರೀದಿಸುವ ಶುಭಯೋಗ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಸುಖ ಸಂತೋಷ ದೊರೆಯುತ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳ ಕಾಟ ದೂರವಾಗುತ್ತದೆ. ಸಕಲ ಸಂಕಷ್ಟ ಪರಿಹಾರವಾಗುತ್ತದೆ ಮತ್ತು ಕೋಟಿ ಪಟ್ಟು ಅಧಿಕ ಫಲ ಲಭಿಸುತ್ತದೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರವು ಕಲಿಕಲ್ಮಶವನ್ನು ನಾಶ ಮಾಡುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಈ ಮನೆಮದ್ದು ಸ್ಮರಣೆ ಶಕ್ತಿಯನ್ನು ವೃದ್ಧಿಸುತ್ತದೆ. ಮಕ್ಕಳಿಗೆ ಸ್ಮರಣೆ ಶಕ್ತಿ ಕಡಿಮೆ ಇದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಪ್ರತಿದಿನ ರಾತ್ರಿ 4 ಬಾದಾಮಿಯನ್ನು ಸ್ವಲ್ಪ ನೀರಿನಲ್ಲಿ ನೆನೆಸಿಡಿ. ಈ ನೀರು ತಣ್ಣಗಾದ ಬಿಸಿ ನೀರಾಗಿರಬೇಕು. ಮರುದಿನ ಈ ಬಾದಾಮಿಯನ್ನು ಮಕ್ಕಳಿಗೆ ತಿನ್ನಿಸಿ ಮತ್ತು ನೀರನ್ನು ದೊಡ್ಡವರು ಕುಡಿಯಿರಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. श्रीधराधिनायकं श्रितापवर्गदायकं श्रीगिरीशमित्रमम्बुजेक्षणं विचक्षणम्। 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 श्रीधराधिनायकं श्रितापवर्गदायकम् श्रीगिरीशमित्रमम्बुजेक्षणं विचक्षणम् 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 श्रीधराधिनायकं श्रितापवर्गदायकम् श्रीगिरीशमित्रमम्बुजेक्षणं विचक्षणम्। श्रीधराधिनायकं श्रितापवर्गदायकम् श्रीगिरीशमित्रमम्बुजेक्षणं विचक्षणम् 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 श्रीधराधिनायकं श्रितापवर्गदायकम् श्रीगिरीशमित्रमम्बुजेक्षणं विचक्षणम्।